मिथ्या भाषणं न करिष्यामि। अद्य आरभ्य अहं समयेन आगमिष्यामि। अद्य आरभ्य आईआईटी मध्ये कार्यक्रमः अस्ति। अद्य आरभ्य आईआईटी मध्ये विविधाः कार्यक्रमाः भविष्यन्ति। अद्य आरभ्य आईआईटी मध्ये सम्मर्दः जनाः आगच्छन्ति बहु, तो सम्मर्दः भविष्यति। अद्य आरभ्य अहम् आंग्लम् अपि पठिष्यामि अथवा पठिष्यामि। स्पष्टम् अभवत् वा? अद्य आरभ्य इत्युक्ते आज से स्टार्ट कर, हाँ अद्य आरभ्य आज से स्टार्ट, आज से मैं ऐसा नहीं करूँगा, इत्युक्ते अद्य आरभ्य अहम् सत्यम् एव वदिष्यामि। अद्य आरभ्य अहम् असत्यम् न वदिष्यामि। यदा गृहे कोऽपि बालकः त्रुटिः करोति, पिता अथवा माताजि ताडयति, बालकः वदति माताजि अद्य त्यजतु अथवा क्षमां ददातु, अद्य आरभ्य अहं न करिष्यामि। समीचीनं? यदि वाक्यानि वक्तुं शक्नुवन्ति? अद्य आरभ्य भवन्तः किं किं करिष्यन्ति? अद्य आरभ्य अहं विदेशीवस्तु उपयोगं न करोमि। हा, विदेशीवस्तु उपयोगं न करिष्यामि। अद्य आरभ्य अद्य आरभ्य अहं समयत्रये भोजनं करिष्यामि। इदानीं भवति वदति कल्पना पुस्तकं पठामि, आर्यः वदतु अस्ति
बहु सम अत्र आसी हां और मम कक्षा स्वाहा आसी मम कक्षा यदिने भूतले आसी अद्य उपरि अस्ति समीचीनं हाँ महोदय अभी भार मम द्विचक्रिका अस्वस्थ स्वस्थ सम्यक् नास्ति असम्यक् आसीत् हाँ ठीक नास्ति चेत् असम्यक् आसीत् वीरभरता वदतु वास्तविक महोदयः अन्यत्र समये प्रधानमन्त्री आसीत् हाँ अन्यत्र समये पूर्वसमये पूर्वसमये प्रधानमन्त्री आसीत् हाँ इतोपि भवान् पूर्वजन्म
द्विचक्रिका चतुर्चक्रिका च आसन के मार्ग द्विचक्रिका अच्छा द्विचक्रिका चतुर्चक्रिका च आसन अच्छा द्विचक्रिका चतुर्चक्रिका च आसन वीर भक्त वद तो ओके यस वाह वीर आसन आसन वीर मध्ये न भवति ओ यदा तीन से ज्यादा भवति तदा आसन प्रयोग भवति हाँ त्रि हाँ तीन से हाँ मम मम तीसरा द्विना द्विमध्ये न भवति त्रि तीसरा हाँ आसीत् आसीत् मध्ये एकलक् भवति आसीत् आस्ताम् द्विवचने आस्ताम् मम द्विभगिनी आस्ताम् आसीत् आस्ताम् आसन् हाँ भवती वदति किं मत् सप्त आय इति आसन् बहु सूर्य आसम आसी द्वितीय कृते आसन यदा बहवः भवन्ति आसन स्वकीय कृते अहम यदिनी य भूतले आसम अहम य भूतले आसम अहम य हरिद्वारे आसम अहम य विद्यालये न आसम अहम य रामनगरे आसम अहम य कक्षाया न आसम अहम य आपणे न आसम अतः अहम य आईआईटी मध्ये आसम समीचीन सदीय कृते अहम य कक्षाया एक होरा पर्यंतम आसम अथवा अहम य सार्ध षड् वादनतः अष्ट वादन पर्यंतम कक्षायाम आसम अथवा मानविकी विभागे आसम समझ स्पष्ट मतलब न वा अब वाक्य नहीं बदलते हैं हम परैया हाँ परैया भी होते हैं गृह न आसम हाँ परैया गृह न आसम बोलो सो बोलो या परैया प्र परैया बोलते हैं फिर बोलो हम परैया भोजनालय भोजनालय आसम अथवा आसम ठीक आसम ना अहम यह आपण का आसम आपणे आसम आपणे हाँ आपण में आसम आपणे आसम गृहे आसम हाँ घर में था सही है गृहे आसम हाँ अहम द्विवर्ष पूर्वे अत्र न आसम द्विवर्ष पूर्व अत्र न आसम बहुत सब हाँ बोले तो अहम यह कार्यालय न आसम हम गृहे न आसम अनुराग बोलते हैं मतलब एतस्य समये स्य अहम् अत्र न आसम् अत्र न आसम् बहु सुन्दरं स्पष्टं वर्तते वा एवमपि वदतु गगनम् इदानीम् अग्रे चलामः किं तथा करोति कुर्वन्ति द्वित्रः धातवः एवं सन्ति तत्र भिन्नं भवति यथा पठति भवन्ति बहुवचने पठन्ति लिखति लिखन्ति प्रतिलक् करोति वक्तुं तस्य बहुवचने भवन्ति कुर्वन्ति इति भिन्नमासीत् तस्य एकवारं वयं पठामः यथा सः कार्यं करोति अथवा आर्यः कार्यं करोति
भवन्तः कार्यं कुर्वन्ति करोति कुर्वन्ति अस्तु किं कृते अहं करोमि वयं कुर्मः करोमि कुर्मः करोति कुर्वन्ति समीचीनं भिन्न धातु अस्ति अतः आवश्यकमस्ति ज्ञानं करोति कुर्वन्ति करोमि कुर्मः अहं करोमि वयं कुर्मः सः करोति ते कुर्वन्ति भवान् करोति भवन्तः कुर्वन्ति भवती करोति भवत्यः कुर्वन्ति समीचीनम् अग्रे यथा अहं ददामि ददामि दद्मः अहं ददामि वयं दद्मः अहं पत्रम् आर्यस्य कृते ददामि समीचीनम् वयम् आर्यस्य कृते पुस्तकानि दद्मः बहूनि पुस्तकानि दद्मः ददामि दद्मः अहं ददामि वयं दद्मः तया अपनः सः ददाति ते ददति ददाति ददति ददन्ति न भवति सः पठति पठन्ति भवति अस्य भवति किं भवति ददाति ददति सः ददाति ते ददन्ति ददति भवान् ददाति भवन्तः ददति स्पष्टं व्याकरणं कारणात् नियमः भिन्नः भवति एतस्य धातु तत्र व्याकरणशास्त्रमस्ति भिन्नभिन्नसूत्राणि आगच्छन्ति क्वचित् आकारः भवति क्वचित् लोप भवति एवं प्रकारः समीचीनं ददाति ददति ददामि दद्मः करोति कुर्वन्ति करोमि कुर्मः स्पष्टं तथैव यदि स्वीकरोति स्वीकुर्वन्ति स्वीकरोमि स्वीकुर्मः अनुकरोति अनुकुर्वन्ति अनुकरोमि अनुकरणं करोति अथवा नकल् करोति अनुकरणम् अनुकरोति अनुकुर्वन्ति करोति धातु यस्य यस्य पृष्ठे गमिष्यति इति यूज् भवति वस्तु सर्वत्रैव स्वीकरोति स्वीकुर्वन्ति अनुकरोति अनुकुर्वन्ति अनुकरोमि अनुकुर्मः समीचीनम् अग्रे पुनः यथा संख्या भवति न इदानीं यदा आञ्जनेयः समीचीनम् एकः आञ्जनेयः पुल्लिङ्गः अस्ति आञ्जनेयः एकः आञ्जनेयः एकः आञ्जनेयः एका लक्ष्मी स्त्रीलिङ्गमस्ति स्त्रीलिङ्गे एका पुल्लिङ्गे एकः एकः आञ्जनेयः एका लक्ष्मी एका लक्ष्मी पुनः एकं पत्रं पत्रमस्ति एकं पत्रं समीचीनम् एकः आञ्जनेयः एका लक्ष्मी एकं पत्रं त्रिषु लिङ्गेषु भिन्नं भवति पुल्लिङ्गे एकः एकः आर्यः एकः महोदयः एकः हेमन्तः एकः अनुरागः एकः नागेशः एकः एकः पुनः एका सौम्या एका कल्पना समीचीनम् एका महिला एका अध्यापिका एका शिक्षिका एका गायिका स्पष्टम् सप्तमी भवति समीचीनम् इदानीं वाक्यानि वक्तुं शक्नुवन्ति एकं व्यजनं पुनः एकं पुष्पम् एकं काकः आसीत् एकः काकः पुल्लिङ्गः एकः काकः आसीत् एकः शिक्षकः समीचीनम् एकः परमपुरुषः बहु शोभनम् इतोपि वीरभरतः वदतु
एकः रामः आर्यः विद्यालयः सौम्या एकः विद्यालयः पुलिङ्गः एकं पुष्पम् एकं पुष्पं चलना एकं पुस्तकं हा तस्य सामान्यतः एव अस्ति यस्य अन्ते विसर्गः अस्ति यथा अत्र विसर्गः अस्ति विसर्गः एकः महोदयः आञ्जनेयः एकः आञ्जनेयः हेमन्तः एकः हेमन्तः यदि नाम इत्यस्य पृष्ठे विसर्गः अस्ति तु एकः यदा भवति अत्र स्यात् घटी अपि अस्ति पुनः जलसम्मति भवति सीता अस्ति अत्र सीता आकारान्त अस्ति तु एका सीता इति सामान्यं यदि विसर्गः एकः आकारान्त एका सीता पुनः इकारान्त यदि अस्ति तदापि एका घटी स्त्रीलिङ्गमस्ति पुनः यदा नपुंसकलिङ्गम् आगच्छति नगरं किं भवति दिनं यदा भवति दिनं दिनस्य अन्ते महलं भवति एकं दिनम् एकं पुस्तकम् एका टिप्पणीपुस्तिका एकः स्यूतः एका लेखनी समीचीनं हा भवति वदति किं युतकं हा बहु समीचीनं भवति वदतु एका एका टिप्पणी पुस्तिका समीचीनम् इतोपि इतः वदन्तु पुस्तकं पुस्तकं वृक्षं वृक्षः एकः वृक्षः एकः चित्रोत्तरकः द्वारम् एकं द्वारं समीचीनं एका उत्पीठिका कृष्णफलकं समीचीनम् इदानीम् अग्रे चलामि इदं भोजनसम्बन्धिवस्तूनां नामानि लिखन्ति अहं वदामि सामान्यतया लिखन् ओदनम् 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 ओदनं जानन्ति समीचीनं पुनः साकं साकं पुनः साकमपि जानन्ति सूपः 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 इत्युक्ते विदलम् ओदनेन सह खादामः तदेव सूपः इत्युक्ते दाल् समीचीनम् अग्रे रोटिका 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 जानन्ति पुनः किं भवति पूरिका पूरि खादन्ति पूरिका पायसं पायसमपि खादन्ति पायसं दुग्धनिर्मितं भवति पायसं रसगोलकं रसगोलकं खादन्ति पायसं खीर् रसगोलकं कृष्णरसगोलकं श्वेतरसगोलकं रसगुल्ल रसगोलकम् इत्युक्ते रसगोलकम् इत्युक्ते रसगुल्ला लाल् लाल् रसगोलकम् पुनः किम् अस्ति दुग्धं दुग्धं सलाटु सलाटु ग तस्य अग्रे विसर्ग ऊकी अत्र सलाटु सला सलाटु स इत्युक्ते स दन्तश सलाटु पुनः तत्र वयं खादनं
कर्कटी सकारनामे अनन्तरं वदामि इदानीं पुनः किं खादति तदि तदि हा तदि तदि मधु हा तदि मधु अपि खादन्ति तदि हा घृतं घृतं चावल अभवत् हा ओदनं भोजनं हा चावल अभवत् प्रारम्भे एव हा पुनः गोधूमः गोधूमः इत्युक्ते गेहूं गोधूमः समीचीनं लिखितवन्तः अग्रे लिखामः पुनः अद्यतन अभी तो नहीं है।